शापमुक्ता हि गायत्री चतुर्वर्गफलप्रदा अशापमुक्ता गायत्री चतुर्वर्गफलान्तका शापमुक्ता हि गायत्री चतुर्वर्गफलप्रदा अशापमुक्ता गायत्री चतुर्वर्गफलान्तका ओम शशि गायत्री ब्रह्मशापविमोचनमन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः भुक्तिमुक्तिप्रदा ब्रह्मशापविमोचनी गायत्री शक्तिः देवता ब्रह्मशापविमोचनार्थे जपे विनियोगः ॐ गायत्रीं ब्रह्मेत्युपासित ॐ गायत्रीं ब्रह्मेत्युपासीत यद्रूपं ब्रह्मविदो विदुः तां पश्यन्ति धीराः सुमनसां वाचमग्रतः ॐ वेदान्तनाथाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात् ॐ देवी गायत्री त्वं ब्रह्म शापत्विमुक्ता भव ॐ अस्य श्री वसिष्ठशापविमोचनमन्त्रस्य विग्रह अनुग्रहकर्ता वसिष्ठ ऋषिः विश्वोद्भव गायत्री छन्दः वसिष्ठ अनुग्रहिता गायत्री शक्तिः देवता वसिष्ठशापविमोचनार्थे जपे विनियोगः ॐ सोऽहम् अर्कमयं ज्योतिरहं शिवात्मज्योतिरहं शुक्रः सर्वज्योतिरसः अस्म्यहम् इत्युक्त्वा योनिमुद्रां प्रदर्श्य गायत्री त्रयं पठित्वा ॐ देवी गायत्री त्वं वसिष्ठशापात् विमुक्तो भव ॐ अस्य श्री विश्वामित्रशापविमोचनमन्त्रस्य नूतनसृष्टिकर्ता विश्वामित्र ऋषिः वाग्देहा गायत्री छन्दः वाग्देवा गायत्री छन्दः विश्वामित्रानुग्रहिता गायत्री शक्तिः देवता विश्वामित्र शापविमोचनार्थे जपे विनियोगः ॐ गायत्री भजाम्यग्निमुखीं विश्वगर्भां यदुद्भवाः देवाश्चक्रीरे विश्वसृष्टिं तां कल्याणीं इष्टकरीं प्रपद्ये यन्मुखान्निःसृतो अखिलवेदागर्भः शापमुक्ता तु गायत्री सफला न कदाचन शापात् उत्तरीता सा तु मुक्तिभुक्तिफलप्रदा प्रार्थना ब्रह्मरूपिणी गायत्री दिव्ये सन्ध्ये सरस्वती अजरे अमरे चैव ब्रह्मयोने नमोऽस्तु ते ब्रह्मशापात् विमुक्ता भव वसिष्ठशापात् विमुक्ता भव विश्वामित्रशापात् विमुक्ता भव इति श्री गायत्री शाप इति श्री गायत्री शापविमोचनम्।